ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् ॐ महागणाधिपतये नमः। मम उपात्त दुरितक्षयद्वारा श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थं महन्यासपारायणं करिष्ये। अथातः पञ्चाङ्गरुद्राणां न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं व्याख्यास्यामः। या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकसीः शिखायै नमः। अस्मिन्महत्यर्नवेऽन्तरिक्षे भवाधि तेषागुं सहस्रयोजने वधन्वानि तन्मसि शिरसे नमः। सहस्राणि सहस्रशो ये रुद्राधिभूम्यां तेषागुं सहस्रयोजने वधन्वानि तन्मसि ललाटाय नमः। अगुंसस्सुचिषद्वसुरन्तरिक्षसद्धोता वेदिषदतिर्धित्तुरो नसतु वृषद्वरसदृतसद्यो मसदव्या गोजा रतजा अद्रिजा ऋतं बृहतु भ्रुवोर्मध्याय नमः। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्। नेत्राभ्यां नमः। नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च। कर्णाभ्यां नमः। मानस्तोकेतनये मान आयुष्मानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते। नासिकायै नमः। अवतत्यधनुस्त्वगुं सहस्राक्षसतेषु धे निशीर्य शल्यानां मुखा शिवो नः सुमना भव। मुखाय नमः। नीलग्रीवाश्चितिकण्ठाः शर्वा अधः क्षमाचराः तेषागुं सहस्रयोजने वधन्वानि तन्मसि कण्ठाय नमः। नीलग्रीवाश्चितिकण्ठादिवगुं रुद्रावुपश्रिताः तेषागुं सहस्रयोजने वधन्वानि तन्मसि उपकण्ठाय नमः। नमस्ते अस्त्वायुधाय नातताय धुष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने बाहुभ्यां नमः। याते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा उपबाहुभ्यां नमः। परिणो रुद्रस्य हेतुर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामघवध्यस्तनुष्वमेध्वस्तोकायतनयाय मृडया मणिबन्धाभ्यां नमः। ये तीर्थानि प्रचरन्ति श्रुकावन्तो निषङ्गिणः तेषागुं सहस्रयोजने वधन्वानि तन्मसि हस्ताभ्यां नमः। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः। अङ्गुष्ठाभ्यां नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। तर्जनीभ्यां नमः। अघोरेभ्यो थघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। मध्यमाभ्यां नमः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। अनामिकाभ्यां नमः। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवों। कनिष्ठिकाभ्यां नमः। नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः। हृदयाय नमः। नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः। पृष्ठाय नमः।
नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कक्षाभ्यां नमः नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः पार्श्वाभ्यां नमः विद्यं धनुः कपर्दिनो विशल्यो बाणवागुम्भुता अनेशन्नशेषव आभुरस्य निषङ्गधिः जठराय नमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदादारपृथिवीं ज्यामुते मां कस्मै देवाय हविषा विधेम नाभ्यै नमः मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि कट्यै नमः ये भूतानामधिपतयो विशिकाशक्कपर्दिनः तेषागुं सहस्रयोजने वधन्वानि तन्मसि गुह्याय नमः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् तेषागुं सहस्रयोजने वधन्वानि तन्मसि अण्डाभ्यां नमः सशिरा जातवेदाः अक्षरं परमं पदं वेदाभागुं शिरसि माता आयुष्मन्तं करोतु माम् अपानाय नमः मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानोवधिः पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः ऊरुभ्यां नमः एष ते रुद्रभागस्तं जुषस्वतेन वशेन परो मूजवतोतीह्यवत तथन्वा पिनाकहस्तकृत्तिवासाः जानुभ्यां नमः सगुं सृष्टजित्स्वमपाबाहुशभ्योर्ध्वधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः जङ्घाभ्यां नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत् सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु गुल्भाभ्यां नमः ये पथां पतिरक्षय ऐलभृदायं युधः तेषागुं सहस्रयोजने वधन्वानि तन्मसि पादाभ्यां नमः अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषकु अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः कवचाय नमः नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च उपकवचाय नमः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः तृतीयनेत्राय नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्त्रियोर्यां याश्च ते हस्त इषवः पराता भगवो वपा अस्त्राय फटु य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि इति दिग्बन्धः ॐ नमो भगवते रुद्रायेति नमस्कारं न्यसेत् ॐ मूर्ध्ने नमः नं नासिकायै नमः मों ललाटाय नमः भं मुखाय नमः गं कण्ठाय नमः वं हृदयाय नमः तें दक्षिणहस्ताय नमः रुं वामहस्ताय नमः द्राम्नाभ्यै नमः यं पादाभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः पादाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ऊरुमध्यमाभ्यां नमः अघोरेभ्यो थघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः हृदयाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् मुखाय नमः
ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवों मूर्ध्ने नमः। अस्य श्री हंस गायत्री स्तोत्र महामन्त्रस्य अव्यक्तपरब्रह्म ऋषिः अनुष्ठुप् छन्दः परमहंसो देवता हंसां बीजं हंसीं शक्तिः हंसूं कीलकं परमहंस प्रसाद सिद्ध्यर्थे जपे विनियोगः। हंसाम् अंगुष्ठाभ्यां नमः हंसीं तर्जनीभ्यां नमः हंसूं मध्यमाभ्यां नमः हंसैं अनामिकाभ्यां नमः हंसौं कनिष्ठिकाभ्यां नमः हंसः करतलकरपृष्ठाभ्यां नमः हंसां हृदयाय नमः हंसीं शिरसे स्वाहा हंसूं शिखायै वषटु हंसैं कवचाय हुं हंसौं नेत्रत्रयाय वंषटु हंसः अस्त्राय फटु भूर्भुवस्सुवरोमिति दिग्बन्धः। ध्यानम् गमागमस्तं गमनादिशून्यं चिद्रूपदीपं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्थं नमामि हंसं परमात्मरूपं। देहो देवालयः प्रोक्तो जीवो देवः सनातनः त्यजेज्ञाननिर्माल्यं सोऽहं भावेन पूजयेतु। हंस हंसः परमहंसः सोऽहं हंसः सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयातु। हंस हंसेति यो ब्रूयाद्धंसो नाम सदाशिवः एवं न्यासविधिं कृत्वा ततः सम्पुटमारभेत्। अथ सम्पुटीकरणम् इन्द्रादीन् दिक्षु विन्यस्य ॐ भूर्भुवस्सुवः ॐ त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सूरमिन्द्रम् हुवेनुशक्रं पुरुहूतमिन्द्रग् स्वस्ति नो मघवाधात्विन्द्रः। ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे इन्द्राय नमः ॐ भूर्भुवस्सुवः ॐ नं त्वं नो अग्ने वरुणस्य विद्वां देवस्य हेडो वयासि शिष्ठाः यजिष्ठो वह्नितमस्वोऽसु च नो विश्वाद्वेषागुंसि प्रमुमुग्ध्यस्मतु। ॐ नमो भगवते रुद्राय ॐ नम् आग्नेयदिग्भागे अग्नये नमः ॐ भूर्भुवस्सुवः ॐ सुगं नः पन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजाः यस्मिन्नेनमभ्यषिञ्चं तदेवाः तदस्य चित्रगुं हविषा यजाम। ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे यमाय नमः ॐ भूर्भुवस्सुवः ॐ भं असुन्वन्तमयजमानमिच्छस्तेन स्येत्यां तस्करस्यान्वेषि अन्यमस्मदिच्छसात इत्या नमो देवि निरृते तुभ्यमस्तु। ॐ नमो भगवते रुद्राय ॐ भं निरृतिदिग्भागे निरृतये नमः ॐ भूर्भुवस्सुवः ॐ गं तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः अहेडमानो वरुणेह भोज्युरुषगं समान आयुप्रमोषीः। ॐ नमो भगवते रुद्राय ॐ गं पश्चिमदिग्भागे वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वं आनो नियुद्भिष्यति नीभिरध्वरं सहस्रिणीभिरुपयाहि यज्ञं वायो अस्मिन् हविषिमादयस्व यूयं पात स्वस्तिभिः सदा नः। ॐ नमो भगवते रुद्राय ॐ वं वायुव्यदिग्भागे वायवे नमः ॐ भूर्भुवस्सुवः ॐ तें वयगुं सोमं व्रते तव मनस्तनूषु बिभ्रतः प्रजावन्तो असीमहि
इंद्राणी देवी सुभगा सुपत्नी ओम नमो भगवते रुद्राय ओम तें उत्तरदिग्भागे कुबेराय नमः ओम भूर्भुवस्सुवः ओम रुं तमीशानं जगतस्तस्तु षस्पतिं धियं जिन्वमवसे हूमहे वयं पूषा नो यथा वेदसामसद्वृधे रक्षिता पायुरदब्धस्वस्तये ओम नमो भगवते रुद्राय ओम रुं ईशान्यदिग्भागे ईशानाय नमः ओम भूर्भुवस्सुवः ओम द्रां अस्मे रुद्रा मेघना पर्वतासो वृत्रहत्ये भरभूतो सजोषाः यस्यंसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः ओम नमो भगवते रुद्राय ओम द्रां ऊर्ध्वदिग्भागे आकाशाय नमः ओम भूर्भुवस्सुवः ओम यं श्योना पृथिवीभवा वृक्षरा निवेशनि यच्छानः शर्म सप्रथाः ओम नमो भगवते रुद्राय ओम यं अधो दिग्भागे पृथिव्यै नमः आदौ प्रणवमुच्चार्य व्याहृतिः प्रणवं ततः बीजं मन्त्रं समुच्चार्य मन्त्रां ते बीजमुच्चरेतु अथ दशाङ्गरौद्रीकरणम् ओम भूर्भुवस्सुवः ओम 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 नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सूरमिन्द्रं हुवेनुशक्रं पुरुहूतमिन्द्रगु स्वस्ति नो मघवाधात्पिन्द्रः ओम नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम ओम ललाटस्थाने इंद्राय नमः ओम भूर्भुवस्सुवः ओम नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च त्वं नो अग्ने वरुणस्य विद्वां देवस्य हेडो वयासि श्रेष्ठाः यजिष्ठो वह्नितमस्वोऽसु च नो विश्वाद्वेषागुंसि प्रमुमुख्यस्मतु ओम नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम नेत्रस्थाने अग्नये नमः ओम भूर्भुवस्सुवः ओम नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च सुगं नः पन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चं तदेवाः तदस्य चित्रगुं हविषा यजाम ओम नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम कर्णस्थाने यमाय नमः ओम भूर्भुवस्सुवः ओम भं ओम नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च असुन्वन्तमयजमानमिच्छस्तेन सेत्यां तस्करस्यान्वेषि अन्यमस्मदिच्छसात इत्या नमो देवि निरुते तुभ्यमस्तु ओम नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम भं मुखस्थाने निरुतये नमः ओम भूर्भुवस्सुवः ओम गं ओम नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः अहेडमानो वरुणेह भोज्युरुषगं समान आयुप्रमोषेः ओम नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम गं बाहुस्थाने वरुणाय नमः ओम भूर्भुवस्सुवः ओम वं ओम नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च आनो नियुद्भिष्यति नेभिरध्वरम्
सहस्रणीभिरुपयाहि यज्ञं वायो अस्मिन् हविषिमादयस्व यूयं पात स्वस्तिभिः स्वदानः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ वं नासिकास्थाने वायवे नमः ॐ भूर्भुवस्सुवः ॐ तीं ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च वयं सोमं व्रते तव मनस्तनूषु बिभ्रतः प्रजावन्तो असीमहि इन्द्राणी देवी सुभगा सुपत्नी ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ तीं जठरस्थाने कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ रुं ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तमीशानं जगतस्थस्तु षष्पतिं धियं जन्ममवशे हूमहे वयं पूषा नो यथा वेदसामसद्वृधे रक्षिता पायुरदब्धस्वस्तये ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ रुं नाभिस्थाने ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्रां ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अस्मे रुद्रा मेहना पर्वता स्ववृत्रहत्ये भरभूतो सजोषाः यस्यंसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ द्रां मूर्ध्निस्थाने आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च श्योना पृथिविभवा वृक्षरा निवेशनि यच्छानः शर्म सप्रथाः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ यं पादस्थाने पृथिव्यै नमः प्रणवं व्याहुतिं बीजं शम्भवे च ततः परं दिङ्मन्त्रं शम्भवे चान्तं बीजं प्रणवमुच्चरेत् अथ षोडशाङ्गरौद्रीकरणम् ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ अं विभूरसि प्रवाहणो रौद्रेणानीकेन पाहि माग्नेऽपि ब्रूहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ अं शिखायै नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ आं वह्निरसिहं यवाहनो रौद्रेणानीकेन पाहि माग्नेऽपि ब्रूहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ आं शिरसे नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ इं श्वात्रोऽसि प्रचेता रौद्रेणानीकेन पाहि माग्नेऽपि ब्रूहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ इं मूर्ध्ने नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ ईं तुथोऽसि विश्ववेदा रौद्रेणानीकेन पाहि माग्नेऽपि ब्रूहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ ईं ललाटाय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ उं उशिगसि कविरौद्रेणानीकेन पाहि माग्नेऽपि ब्रूहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ उं नेत्राभ्यां नमः
ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ ॐ अङ्घारिरशिबम्भारि रौद्रेणानीकेन पाहि माग्नेऽपि ब्रूहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ ॐ कर्णाभ्यां नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ अरुं अवस्युरसिदुवस्वान् रौद्रेणानीकेन पाहि माग्नेऽपि ब्रूहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ रुं मुखाय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ अरूं सुन्ध्यूरसिमार्जालीयो रौद्रेणानीकेन पाहि माग्नेऽपि ब्रूहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ अरुं कण्ठाय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ अलुं सम्राडसि कृशानूरौद्रेणानीकेन पाहि माग्नेऽपि ब्रूहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ अलुं बाहुभ्यां नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ अलुं परिषद्योऽसि पवमानो रौद्रेणानीकेन पाहि माग्नेऽपि ब्रूहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ अलुं हृदयाय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ ऐं प्रतक्वासि नभस्वान् रौद्रेणानीकेन पाहि माग्नेऽपि ब्रूहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ ऐं नाभ्यै नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ ऐं असमृष्टोऽसि हव्यसूदो रौद्रेणानीकेन पाहि माग्नेऽपि ब्रूहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ ऐं कट्यै नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ ॐ ऋतधामासि सुवर्ज्योतिरौद्रेणानीकेन पाहि माग्नेऽपि ब्रूहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ ॐ ऊरुभ्यां नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ औं ब्रह्मज्योतिरसि सुवर्धामा रौद्रेणानीकेन पाहि माग्नेऽपि ब्रूहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ औं जानुभ्यां नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ अं अजोऽस्येकपाद्रौद्रेणानीकेन पाहि माग्नेऽपि ब्रूहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ अं जङ्घाभ्यां नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ अहः अहिरसि बुद्धियो रौद्रेणानीकेन पाहि माग्नेऽपि ब्रूहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ अहः पादाभ्यां नमः त्वगस्तिगतैः सर्वपापैः प्रमुच्यते सर्वभूतेष्वपराजितो भवति ततो भूतप्रेतपिशाच ब्रह्मराक्षसयक्षयमदूतशाकिनी ढाकिनी सर्पश्वापदवृश्चिकतस्करज्वराद्युपघाताः
सर्वे ज्वलन्तं पश्यन्तु मां सकुटुम्बं रक्षन्तु। मनोज्योतिर्जुषतामाद्यं विच्छिन्नं यज्ञगुं समिमं दधातु। बृहस्पतिस्तनुतामिमं नो विश्वे देवा इह मादयन्ताम्। गुह्याय नमः। अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुषासम्। यह्वायुव प्रवयामुज्जिहानाः प्रभानवशिस्रतेनाकमच्छा नाभ्यै नमः। अग्निर्मूर्धा दिवः ककुत्पतिः पृथिव्या अयम् अपागुं रेतागुं सिजिन्वति। हृदयाय नमः। मूर्धानं दिवो अरतिं पृथिव्या वैश्वानरमृताय जातमग्निं। कविगुं सम्राजमतिथिं जनानामासन्नापात्रं जनयन्त देवाः। कण्ठाय नमः। मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम्। उरोर्वरीयो वरिवस्ते अस्तु जयन्तुं त्वामनुमदन्तु देवाः। मुखाय नमः। जातवेदा यदि वा पावकोऽसि वैश्वानरो यदि वा वैद्युतोऽसि। सम्प्रजाभ्यो यजमानाय लोकम् ऊर्जं पुष्टिं दददभ्याववृत्स्व। शिरसे नमः। ब्रह्मात्मन्वदसृजत तदकामयत समात्मनापद्येयेति। आत्मन्नात्मन्नित्यामन्त्रयत तस्मै दशमगुं हूतः प्रत्यशृणोतु। स दशहूतो भवतु। दशहूतो हवैनामैषः तं वा एतं दशहूतगुं सन्तम्। दशहोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः। आत्मन्नात्मन्नित्यामन्त्रयत तस्मै सप्तमगुं हूतः प्रत्यशृणोतु। स सप्तहूतो भवतु। सप्तहूतो हवैनामैषः तं वा एतगुं सप्तहूतगुं सन्तम्। सप्तहोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः। आत्मन्नात्मन्नित्यामन्त्रयत तस्मै षष्ठगुं हूतः प्रत्यशृणोतु। षड्ढूतो भवतु। षड्ढूतो हवैनामैषः तं वा एतगुं षड्ढूतगुं सन्तम्। षड्ढोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः। आत्मन्नात्मन्नित्यामन्त्रयत तस्मै पञ्चमगुं हूतः प्रत्यशृणोतु। स पञ्चहूतो भवतु। पञ्चहूतो हवैनामैषः तं वा एतं पञ्चहूतगुं सन्तम्। पञ्चहोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः। आत्मन्नात्मन्नित्यामन्त्रयत तस्मै चतुर्थगुं हूतः प्रत्यशृणोतु। स चतुर्हूतो भवतु। चतुर्हूतो हवैनामैषः तं वा एतं चतुर्हूतगुं सन्तम्। चतुर्होतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः। तमब्रवीतु। त्वं वै मेनेदिष्टगुं हूतः प्रत्यश्रौषीः त्वयैनानाख्यातारजिति। तस्मान्नुहै रागुश्चतुर्होतार इत्याचक्षते तस्मात् शुश्रूषुः पुत्राणागुं हृद्यतमः। नेदिष्ठो हृद्यतमः। नेदिष्ठो ब्रह्मणो भवति य एवं वेद इति आत्मरक्षा कर्तव्या। येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम्। येन यज्ञस्त्रायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माणि प्रचरन्ति धीरायतो वाचा मनसा चारुयन्ति। यत्संवितमनुसंयन्ति प्राणिनस्तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदधेषु धीराः। यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च यज्ञोतिरन्तरमृतं प्रजासु
यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु सुषारथिरश्वानि वयं मनुष्यान्ने नीयते भीषुभिर्वाजिन इव हृत्प्रतिष्ठं यदजिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् रुचः सामयजोगुंश यस्मिन् प्रतिष्ठारधनाभाविवाराः यस्मिग्गुश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यदत्र षष्ठं त्रिशतगुं सुमीरं यज्ञस्य गुह्यं नवनावमाय्यं दशपञ्चत्रिंशतं यत्परं च तन्मे मनः शिवसङ्कल्पमस्तु यज्जाग्रतो दूरमुपैति दैवं तदु सुप्तश्च तथैवैति दूरं गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन द्यौ पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदयं ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यं चाप्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु एकादशशतं च सहस्रं चायुतं च नियुतं च प्रयुतं चार्बुदं च न्यर्बुदं च समुद्रश्च मध्यं चान्तश्च परार्थश्च तन्मे मनः शिवसङ्कल्पमस्तु ये पञ्चदशशतकं सहस्रमयुतं न्यर्बुदं च ते अग्निचित्येष्टकास्तगुं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु यस्येदं धीराः पुनन्ति कवयो ब्रह्माणमेतं त्वावृणत इन्दुं स्थावरं जङ्गमं जौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव यत्परात् चैव यत्परं यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरो ब्रह्मा तत्परात् परतो हरिः तत्परात् परतोऽधीशस्तन्मे मनः शिवसङ्कल्पमस्तु या वेदादिषु गायत्री सर्वं व्यापी महेश्वरी ऋग्यजुस्सामाधर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रणवं परमेश्वरं यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोभिर्जुष्टं धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तमुत विश्वतस्फात् संबाहुभ्यां नमति सम्पतत्रैर्या वा पृथिवी जनयन् देव एकस्तन्मे मनः शिवसङ्कल्पमस्तु चतुरो वेदानधीयीत सर्वशास्त्रमयं विदुः इतिहासपुराणानां तन्मे मनः शिवसङ्कल्पमस्तु मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधे पितरं मोतमातरं प्रियामानस्तनुमो रुद्ररीरिषस्तन्मे मनः शिवसङ्कल्पमस्तु मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते तन्मे मनः शिवसङ्कल्पमस्तु ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलं
ऊर्ध्वरेतुं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनःशिवसङ्कल्पमस्तु कद्रुद्राय प्रचेतसे मीढुष्टमाय तं यसे वोचेमस्यन्तमगं हृदे सर्वोऽह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनःशिवसङ्कल्पमस्तु ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विषीमतः सुरुचो वेन आवह स बुध्निया उपमा अस्य विष्टाः सतश्च योनिमसतश्च विभस्तन्मे मनःशिवसङ्कल्पमस्तु यः प्राणतो निमिषतो महित्वैकयिद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनःशिवसङ्कल्पमस्तु य आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनःशिवसङ्कल्पमस्तु गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीगुं सर्वभूतानां त्वामिहोपह्वये श्रियं तन्मे मनःशिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विमेश तस्मै रुद्राय नमो अस्तु तन्मे मनःशिवसङ्कल्पमस्तु नमकं चमकं चैव पुरुषसूक्तं च नित्यशः महादेवेन तत्तुल्यं तन्मे मनःशिवसङ्कल्पमस्तु ययिदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनःशिवसङ्कल्पमस्तु शिवसङ्कल्पगुं हृदयाय नमः। ॐ सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्ञायागुंश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामतु शासनानशने अभि तस्माद्विराड जायत विराजो अधिपूरुषः स जातो अच्चरिच्यत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म यद्मशरद्धविः सप्तास्यासन् परिधयः त्रिसप्त समिधः कृताः देवा यद्यज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतं पृषदाद्यं पशुगुस्तागुश्चक्रे वायुव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः रजस्सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः गावोह जज्ञिरे तस्माद्जाता अजावयः यत्पुरुषं यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु कावोरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः मूरो तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृतह्य भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः पुरुषसूक्तकं शिरसे स्वाहा
अध्यस्सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमायानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा उत्तरनारायणगुं शिखायैव षटु आशुशिशानो वृषभो न युध्मो घनाघनः क्षोभणश्चर्षणीनां संक्रन्दनो निमिष एकवीरस्य तगुंसेना अजयत्साकमिन्द्रः संक्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुश्यवनेन धृष्णुना तदिन्द्रेण जयत तत्सहध्वं युधो नर इषुहस्तेन वृष्णा स इषुहस्तैः स निषङ्गिभिर्वशी सकृस्रष्टा स युध इन्द्रो गणेन सगुं सृष्टचित्स्वमपाबाहुशर्ध्योर्ध्वधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेनाः प्रणुनो युधाजयन्नस्माकमेध्यवितारथानां गोत्रभिदं गोविदं वज्रबाहुं जयन्तमज्मप्रमुणं तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखा योनुसगुं रभध्वम् बलविज्ञायस्थविरप्रवीरः सहस्वान् वाजी सहमानवुग्रः अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवितु अभिगोत्राणि सहसा गाहमानो दायो वीरस्य तमन्युरिन्द्रः दुश्चवनप्रुतनाषाढयुध्योऽस्माकगुंसेन अवतु प्रयुत्सु इन्द्र आसां नेता बृहस्पतिर्दक्षिणा यज्ञः पुरयेतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतोऽयं त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं शर्धवुग्रं महामनसां भुवनच्यमानां घोषो देवानां जयतामुदस्थात् अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकं यायिषवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु उद्धर्षयमघवन्नायुधान्युत्सत्वनां मामकानां महागुंसि उद्वृत्रहन् वाजिनां जयतामेतु घोषः उपप्रेत जयता नरस्थिरा वस्सन्तु बाहवः इन्द्रो वश्यर्म यच्छत्वना धृष्या यथा सथा अवसृष्टा परापतशरं ये ब्रह्मसंसिता गच्छामित्रान् प्रविशमैषां कंचनोच्छिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयं त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव इन्द्रो नस्तत्र वृत्रः विश्वाः शर्म यच्छतु ॐ नमो भगवते रुद्राय आशुशिशानो कवचाय हुम् प्रतिपूरुषमेककपालां निर्वपत्येकमतिरिक्तं यावन्तो गृह्यास्मस्तेभ्यः कमकरं वशूनागुं शर्मासि शर्म यजमानस्य शर्म मे यच्छैक एव रुद्रो न द्वितीया यतस्थ आकुस्थ्ये रुद्रपशुस्तं जुषस्वैषते रुद्रभागः सहस्वस्राम्बिकया तं जुषस्व भेषजं गवेश्वाय पुरुषाय भेषजमधो अस्मभ्यं भेषजगुं सुभेषजं यथा सती
सुगं मेषाय मेष्या अवाम्ब रुद्रमदिमह्यवदेवं त्र्यम्बकं यथा न श्रेयसः करत्यथा नो वश्य सः करत्यथा नः पशुमतः करत्यथा नो व्यवसायजातु त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतातु एष ते रुद्रभागस्थं जुषश्वसेनावशेन परो मूजवतोति ह्यवततधन्वा पिनाकहस्तकृत्तिवासाः प्रतिपूरुषमेककपालां निर्वपति जाता एव प्रजा रुद्रान् निरवदयते एकमतिरिक्तं जनिष्यमाणा एव प्रजा रुद्रान् निरवदयते एककपाला भवन्ति एकथैव रुद्रं निरवदयते नाभिघारयति यदभिघारयेतु अन्तरवचारिणगुं रुद्रं कुर्यात् एकोल्मुखेन यन्ति तद्धि रुद्रस्य भागधेयम् इमां दिशं यन्ति एषा वै रुद्रस्य दिक् स्वायामेव दिशि रुद्रं निरवदयते रुद्रो वा अपशुकाय आहुत्यैनातिष्ठता असौ ते पशुरिति निर्दिशेद्यं द्विष्यात् यमेव द्वेष्टि तमस्वै पशुं निर्दिशति यदि न द्विष्यात् आखुस्ते पशुरिति ब्रूयात् न ग्राम्यान् पशून् हिनस्ति नारण्यान् चतुष्पथे जुहोति एष वा अग्नीनां पड्वीशो नाम अग्निवत्येव जुहोति मध्यमेन पर्णेन जुहोति सृघ्येष अथो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रं निरवदयते एष ते रुद्रभागः सहस्वस्राम्बिकयेत्याह शरद्वा अस्याम्बिका स्वसाः तया वा एष हिनस्ति यगुं हिनस्ति तयैवैनगुं सह शमयति भेषजं गव इत्याह यावन्त एव ग्राम्याः पशवः तेभ्यो भेषजं करोति अवाम्ब रुद्रमदिमहीत्याह आशिषमेवैतामाशास्ते त्रयम्बकं यजामह इत्याह मृत्योर्मुक्षीयमामृतादिति वा वै तताः उत्किरन्ति भगस्य लीप्सन्ते मूते कृत्वा सजन्ति यथा जनं यते वशं करोति तादृगेव ततु एष ते रुद्रभाग इत्याह निरवच्यै अप्रतीक्षमायन्ति अपः परिषिञ्चति रुद्रस्यान्तर्हित्यै प्रवायेतेऽस्मान् लोकाच्यवन्ते ये त्र्यम्बकैश्चरन्ति आदित्यं चरुं पुनरेत्य निर्वपति इयं वा अदितिः अस्यामेव प्रतितिष्ठन्ति ॐ नमो भगवते रुद्राय प्रतिपूरुषम् इति नेत्रत्रयाय वंशटु त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुं शर्थो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्यासि शङ्गयस्त्वं पूषा विधतः पाशिनुत्मनाः आवो राजानमध्वरस्य रुद्रगुं होतारगुं सत्य यजगुं रोदस्योः अग्निं पुरातन इत्नो रचित्ताद्धिरण्यरूपमवशे कृणुध्वम् अग्निर्होता निशसादा यजीयानुपस्थे मातुः सुरभावुलोके युवा कविः पुरुनिष्ठः ऋतावाधर्ता कृष्टीनामुतमध्य इत्थः साध्वीमकर्देववीतिं नो अद्य यज्ञस्य जिह्वामविदामगुह्याम् स आयुरागात् सुरभिन्वसानो भद्रामकर्देवहूतिं नो अद्य अक्रन्ददग्निस्तनयन्निवद्योः क्षामारेरिहद्वीरुधः समञ्जन् सद्यो जज्ञानो विहीमिच्छो अक्षतारोदशी भानुना भात्यन्तः त्वे वसूनि पूर्वणीकहोतर्दोषावस्तोरेरिरे यज्ञया सह क्षामेव विश्वा भुवनानि यस्मिन् सगुं सौभगानि दधिरे पावके तुभ्यं ता अङ्गिरस्तमविश्वा सुक्षितयः पृथक् अग्ने कामाय येमिरे अस्यामतं काममग्ने तवोत्यस्यामरयुगुं रयुव सुवीरम् अस्यामवाजमभिवाजयन्तोऽस्यामद्युम्नमजराजरन्ते श्रेष्ठं यविष्ठभारताग्ने द्युमन्तमाभरा वसो पुरुस्पृहगुं रयुम्
सस्वितानस्तन्यतूरोजनस्था अजरेभिर्नानदद्भिर्यविष्टः यः पावकः पुरुतमः पुरूणि पृथून्यग्निरनुजाति भर्वन् आयुष्टे विश्वतो दधदयमग्निर्वरेण्यः पुनस्ते प्राण आयति परायक्ष्मगुं सुवामिते आयुर्दा अग्ने हविषो जुषाणो घृतप्रतीको घृतयो निरेधि घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षतादिमं तस्मै ते प्रतिहर्यते जातवेदो विचर्षणे अग्ने जनामि सुष्टुतिं दिवस्परिप्रथमं यज्ञे अग्निरस्मद्वितीयं परिजातवेदाः तृतीयमप्सु नृमणा अजस्रमिन्धानयेनं जरते स्वाधीः शुचिः पावकवन्द्योऽग्ने बृहद्विरोचसे त्वं घृतेभिराहुतः दृशानो रुक्मपुर्व्याव्यद्यौ दुर्मर्षमायुश्रिये रुचानः अग्निरमृतो अभवद्वयोभिर्यदेनं द्यौरजनयत्सुरेताः आयदिशे नृपतिं तेज आनक्षुतिरेतो निषिक्तं द्यौरभीके अग्निश्यर्धमनवद्यं युवानग्स्वाधियं जनयत्सोदयच्च स तेजीयसा मनसा त्वोत उत शिक्षस्व पत्यस्य शिक्षोः अग्ने राजोऽनुतमस्य प्रभूतो भूयामते सुष्टुतयश्च वस्वः अग्ने सहन्तमाभरद्युम्नस्य प्रासः रयिं विश्वायश्चर्षणीरभ्यासा वाजेषु सा सहतु तमग्ने पृतनासहगुं रयुगुं सहस्व आभरा त्वगुं हि सत्यो अद्भुतो दाता वाजस्य गोमतः वुक्षान्नाय वशान्नाय सोमपृष्ठाय वेधसे स्तोमैर्विधेमाग्नये वद्माहि सूनो अस्यत्मसद्वा चक्रे अग्निर्जनुषाज्मान्नम् सत्वं नवूर्जस नवूर्जं धाराजेवजेरवृकेक्षेष्यन्तः अग्न आयोगुंषि पवस आसुवोर्जमिषं च नः आरे बाधस्वदुत्सुनाम् अग्ने पवस्वस्वपा अस्मे वर्चस्सुवीर्यं दधत्पोषगुं रयिं मयि अग्ने पावकरोचिषा मन्द्रया देवजिह्वया आदेवान् वक्षि यक्षि च स नः पावकती दिवोऽग्ने देवागुम् इहावः उपयज्ञगुं हविश्च नः अग्निः शुचिं व्रततमःशुचिर्विप्रःशुचिः कविः शुचिरोचत आहुतः उदग्ने शुचयस्तव शुक्राभ्राजन्तयीरते तव ज्योतिर्गुष्यच्चयः त्वमग्ने रुद्रो असुरो महो दिवः त्वगुं शर्धो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्यासि शङ्गयः त्वं पूषा विधतः पाशिनुत्मनाः देवा देवेषु श्रयध्वं प्रथमा द्वितीयेषु श्रयध्वं द्वितीयास्तृतीयेषु श्रयध्वं तृतीयाश्चतुर्थेषु श्रयध्वं चतुर्थाः पञ्चमेषु श्रयध्वं पञ्चमाः षष्ठेषु श्रयध्वं षष्ठाः सप्तमेषु श्रयध्वं सप्तमा अष्टमेषु श्रयध्वं अष्टमा नवमेषु श्रयध्वं नवमा दशमेषु श्रयध्वं दशमा एकादशेषु श्रयध्वं एकादशा द्वादशेषु श्रयध्वं द्वादशास्त्रयोदशेषु श्रयध्वं त्रयोदशाश्चतुर्दशेषु श्रयध्वं चतुर्दशाः पञ्चदशेषु श्रयध्वं पञ्चदशाः षोडशेषु श्रयध्वं षोडशाः सप्तदशेषु श्रयध्वं सप्तदशा अष्टादशेषु श्रयध्वं अष्टादशा एकान्नविपुंसेषु श्रयध्वं एकान्नविपुंसा विपुंसेषु श्रयध्वं विपुंसा एकविपुंसेषु श्रयध्वं एकविपुंसा द्वाविपुंसेषु श्रयध्वं द्वाविपुंसास्त्रयो विपुंसेषु श्रयध्वं त्रयोविपुंसाश्चतुर्विपुंसेषु श्रयध्वं चतुर्विपुंसाः पञ्चविपुंसेषु श्रयध्वं पञ्चविपुंसाः षड्विपुंसेषु श्रयध्वं षड्विपुंसाः सप्तविपुंसेषु श्रयध्वं सप्तविपुंसा अष्टाविपुंसेषु श्रयध्वं अष्टाविपुंसा एकान्नत्रिपुंसेषु श्रयध्वं एकान्नत्रिपुंसास्त्रिपुंसेषु श्रयध्वं त्रिपुंसा एकत्रिपुंसेषु श्रयध्वं एकत्रिपुंसा द्वात्रिपुंसेषु श्रयध्वं द्वात्रिपुंसास्त्रयस्त्रिपुंसेषु श्रयध्वं
भूर्भुवस्व स्वाहा त्वमग्ने शतरुद्रीयमिच्छस्त्राय फट् भूर्भुवस्सुवरोमिति दिग्बन्धः अथ पञ्चाङ्गगुं सकुर्जपेतु सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनातिरिक्तं यत्किञ्चिदाभिर्गीर्भिरुदीरयेतु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि।